दामोदराष्टकम्। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियोलूखलादावमानं परामृष्टमत्यन्ततो धृत्य गोप्या रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं करम्भोजयुग्मेन सातङ्गनेत्रं मुहुश्वासकं पत्रिरेखाककण्ठस्थितग्रैव दामोदरं भक्तिबद्धम् इति दृक्स्वलीलाभिरानन्दकुण्ठे स्वकोशं निमज्जन्तमाख्यापयन्तं तदीयेषितज्ञेषु भक्तिर्जितत्वं पुनः प्रेमतस्तं शतावृत्ति वन्दे। वरं देवमोक्षं न मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह। इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्या विरास्तां किमन्यै। इदं ते मुखाम्भोजमत्यन्तनीले हृदं कुन्तलैः स्निग्धरक्तैश्च गोप्या मुहुश्चुम्बितबिम्बरक्ताधरं मे मनस्या विरास्तामलं लक्षलाभै। नमो देव दामोदरानन्द विष्णु प्रसीद प्रभो दुःखजालाब्धिमग्नं कृपादृष्टिवृष्ट्यादिधीरं पदानुगृहाणीश मामज्ञमेध्यक्षिदृश्या कुबेरात्मजौ बद्धमूर्त्यैव यद्वत्त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेम स्वकामे प्रयच्छ न मोक्षे ग्रहो मेऽस्ति दामोदरेह। नमस्तेऽस्तु दाम्ने स्फुरद्दीप्तिधाम्ने त्वदीयोदरायाथ विश्वस्य धाम्ने। नमो राधिकायै त्वदीयप्रियायै नमो अनन्तलीलाय देवाय तुभ्यम्।